अभिषिञ्चति स वाग्मी भवति चतुर्धा मनश्रं जपति स विद्यावान् भवति सर्वणवाक्यं ब्रह्माचार्यवर्णौ विद्यात् न विभेति कदाचनेति यो युग्मां पुरैर्यजति स श्रवणो ममो भवति यो राजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्ताच्च समिद्धिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ब्राह्मयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधो वा जप्त्वा सिद्धमन्त्रो